सब मिथिलावासीके हम निर्मला मिश्रा जय श्री राम कहैत छी। आइ रामललाके प्रकट हुअके आइ अयोध्यामे बहुत सुन्दर दिन अइ। आइ अयोध्या नगर निहाल भऽ रहल अइ, जहाँ हुनकर त्रिपाल हटिकऽ आइ मन्दिर बनऽके जे भूमि पूजन भऽ रहल छनि। सबके जय श्री राम। और हुनकर एकटा हम प्रार्थना कऽ रहल छी, अहाँ सब सुनू। वर्णानाम् अर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायकौ। भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणं याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्थमीश्वरं। वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणं यमाश्रितो हि वक्रोऽपि चन्द्र सर्वत्र वन्दते। सीतारामगुणग्राम पूर्णारायण बिहारिणौ वन्दे विशुद्ध विज्ञानौ कवीश्वर कपीश्वरौ। उद्भवस्थित संहार कारणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं रामवल्लभां। यन्मायावशवर्ति विश्वमखिलं ब्रह्मादिदेवासुरा यत्सत्त्वादमृखैव भाति सकलं रज्जो यथा हेर्भ्रमः। यत्पादप्लवमेकहिमेव भवाम्भोधेस्ततीर्खावतां वन्देऽहं तं शेषकारणपरं रामाख्यमीशं हरिं। नानापुराणनिगमाङ्गं सम्मतं यद् रामायणे निगदितं क्वचिदन्यतोऽपि स्वान्तः सुखाय तुलसी रघुनाथ गाथा भाषा निबन्धमतिमञ्जुलमातनोति। जय श्री राम। कोनो त्रुटि भेल हैत तऽ माफ करब। धन्यवाद।